अथ द्वितीयः सर्गः। विज्ञानभानुमतिकालबलेन दीने दुर्भाष्यसन्तमसन्ततितो जनेन्दे मार्गसतां स्खलति खिन्नहृदो मुकुन्दं दिवा चतुर्मुखमुखः शरणं प्रजग्मुः। नाथः कलौ त्रियुगभूतिरनुद्बभूषो ब्रह्माणमप्यनवतारमनादिदीक्षुः सर्वज्ञमन्यमनवेक्ष्य सकार्यवीर्यं स्मिराननो भुवनजीवनमाबभाषे वेदान्तमार्गपरिमार्गणदीनदूर दैवी प्रजाविशरण करुणापदं नः आनन्दये सुमुखभूषितभूमिभागो रूपान्तरेण सद्गुणनिर्णयेन आदेशमौलिमणिमुज्ज्वलवर्णमेनं बद्धाञ्जलिर्मनुनर्घ्यमदत्तमूर्ध्ना आरावलीम्यो हृदयोदेन्द्रयाज्ञां बिभ्रन्निजानजयुक्तिर्वादेश्यते कालस्य एव समवर्तत नाम यावच्चिन्ताकुलं विविधसाधुकुलं बभूव वेदान्तसन्ततकृतान्तरसं न विद्मः श्रेयो न लभेमहि कथं न वयं बतेति तत्प्रीतये रजतपीठपुरादिवासे देवो विवेशपुरुषं शुभसूचनाय प्राप्ते महाय महिताय महाजनौघे कोलाहलेन सुकुतूहलिनि प्रवृत्ते आविष्टवान् कुशलं पुरुषं प्रकृत्य प्रत्यायन्निजजनान् निजरामृत्यते उत्तुङ्गकेतुशिखरे सकृताङ्गहारो रङ्गान्तरे नटैव किल विस्मयात्मा आभक्ष्य सोत्प्रजनतं शपथानुविद्य मुच्चैरिदं वचनमुच्चतोद्भवाते उत्स्वच्यते जगति विश्वजनीन वृत्तिर्विश्वज्ञ एव भगवान् चिरदयादिहेति सद्दीपवारिणि सप्तकभूतधात्र्यां मध्येऽपि कर्म वैवर्तनामखण्डे काले कलौ सुमिरान्वयलब्धजन्म सन्नद्यगेह कुलमौलिमनिर्द्विजोऽभूत् वेदाद्रिसत्रपीठपुरेश्वराभ्यां ग्रामे विवोचशिवरूप्य नाम हेमाद्रिराजयुराजजिलावृताभास् तस्याभवद्गुरुकुटा कलवोलभूमिः रामादिवेशिदारुशस्त्रमौलिमालं राजाद्यमानगिरिशोभितमद्युवास क्षेत्रं सपादकपदं त्रिलोककेतुं कम्यज्जदाति सततं खलु विश्वभाजात् अर्थं कमप्यनवमं पुरुषार्थहेतुं पुंसां प्रपतामुचितामुचितस्वरूपां कन्यां सुवर्णलसितामवेदविद्यां जिग्राविषवृक्षवप्रतिपादितां सह येमेच्छयोपनिषदेव महाविवेको भक्तैव शुद्धकरणः परमाश्रितालं मिथ्याभिमानरहितपर एव मुख्य स्वानन्दसन्ततिकृता स्वतया द्विजेन्द्र तस्य प्रभोः शरणयो कुलदेवतायां भक्तिं भवन्दनि च धर्मरतस्य धीरः विज्ञातभातपुराणमहारहस्यं यं भट्ट इत्यभिवदन्ति जना विनीतम् गोविन्दसुन्दरकथा सुदया संहृणन् आनन्दयन्न किल केवलमिन्द्रियाणि किन्तु प्रभो रजतपीठपुरे पदाभ्यां श्रीवल्लभस्य वशतामपि दैवतानाम् इत्थं हरेर्गुणकुशासदया तृप्तो नैर्गुण्यवादिषु जनेषु विसाग्रहेषु तत्त्वे स कालचलधीरति संशयालुर्धीमान्तया श्रवणतोदिताय प्रदाद्यो त्रतायाय एव नरकात्सहि पुत्रनाम मुख्यावनं न सुलभं पुरुषार्थपूर्णात् तस्मात् समस्तविधिपत्यमवद्यहीनं विद्याकराकृतिभवेमहिकैरुपायै पूर्वेऽपि कड्डमपराशरपाण्डुमुख्या यच्छेवया गुणगणाढ्यमपत्यमापुः सम्पूर्णसद्गुणतमं करुणामृताब्धिं नारायणं कुलपतिं शरणं व्रजेम इत्थं विचिन्त्य स विचिन्त्य मनन्यबन्धो प्रेतं व्रतं रजतपेटपुरादिवासन् भक्त्या भवाब्धि भवभङ्गदया शुभात्मा विजये भुजङ्गशयनं दिशरब्धकारम् पत्न्या समं भगवतः स भजन् पदाब्जन् भोगान् लघूनपि पुनर्लगयाञ्चकार दान्तं स्वयं च हृदयं दमयाञ्चकार स्वच्छं च देहमधिकं विमलीचकार त्रिवै प्रतो त्रिवै प्रौरतमुखे विविधैत्वृताग्रे जयापति गुणगणार्णवपुत्रकामो सम्पूर्णपूरुषतो यतं नितान्तं देवेरिताव्योपुरादिकश्यपौतो नाथस्य पूर्वकरुणा सुदयाभिषिक्तं श्रीश्रीधर प्रजतिचार शरीरयष्टि भूरिव्रतप्रभव दिव्यसुकान्तिमन्तो तौ देशोद्यमतिमात्रमतालभेताम् कान्ताच्युतौ समुचितेत भवारगर्भं सा भूसुरेन्द्रदुहितां जगतां सुखायाम् अक्षाम्बरे वरजिनी परिपूरिताश भाविन्यपास्ततमसं विदुमाद्यपक्षात्
तं पूर्वपक्षसितबिम्बवमे प्रवर्धं यावद्विजेन्द्रवनिता सुषवेत्र तावत् अंशेन वायुरवतीर्यस्वरूपिपीठे विष्णुं प्रणम्य भवनं प्रययाव तदीयम् सम्पूर्णदक्षिणजनं नवराजमान द्वारान्तरं परमसुन्दरमन्दिरं तत् राजीव सत्पुरवरं भुवनादिराज निष्ठाश्रयन् परमसो भगवान् विवेशः सन्तुष्यतां सकलसन्निकरैरसद्भिः खद्येत वायुरमावीरभोत्रे दिव्याम् आख्यान्यतीव सुरदुन्दवीन्द्रसादां प्राशाविकौतुकवशैरिहा मानवैश्यम् नाथं निषेव्य भवनानतिदूरमाप्तः राज्ञो महाप्रकृतिविनादपूर्वाम् पुत्रोद्भवश्रवणतो महदाप्य सौख्यं ज्ञानं परोक्षपदमाप्यमते हेतुम् आविश्य वेश्य निजानन्दनवीन्दुवक्त्रं भूयो विनन्द्य समुकुन्ददयां प्रवन्द्य जातस्य तस्य गुणजातवहस्य जात कर्मादिकर्मनिवहं विदते सुकर्म ज्ञानार्थमेव यदभूषदेव यद्वासुदेव पतिभक्तिरतत्सदासु तद्वासुदेव मदमन्वनरेन्द्र स्थानेन यन्निगदितं सुतनामकर्त्र पाठुं पयान्ति जुजुवे किल गोप्रदोस्मै पूर्वालयस्वरसोनुतया प्रजातः निर्वाणहेतुमलभीष्टपरात्मविद्यां दानं ध्रुवं फलति पात्रगुणानुकूल्यात् अत्रस्थमेव सततं परिपुल्लचक्षुः काद्यविडम्बितनवेन्दुजगत्यनर्घ्यं तत्पुत्ररत्नमुपगृह्य कदाचिदर्थः स्वस्वामिने वधूपायनमार्पयत्सः नत्वा हरिं व्रजतवेटपुरादिवासः बालस्य सम्पदमनापदमर्थयित्वा साकं सुतेन परिवारजन्यासो प्रयन्निशीतसमये निजमेव धाम दोषे युषं समामनेन वनेति भीमे तत्क्रीडितग्रहयैकतमं तुतोद उद्यान्तरक्तमवलोकतमभ्यधायि तेनाप्ययो न शिरुत्यतमेष इत्थम् आविश्य पूरुषमुवाच महाग्रहसान् सद्विहाररमयो वनगात् समस्तान् यच्छक्तिगुप्तिरहितानमस्मि हन्तुं लोकेश्वरस्तपत भारतमखिलेति स्तन्येन बालमुनतोष्यमोत्स्वधाम्नो माता कदाचन ययौ विरहासहापि विश्वस्य विश्वपरिपालकपालनाय कन्यां निजामनुगुणां किल भीरुरेश सपालकं प्रदृशं परिशान्तयन्ति मुग्धाक्षरेण वर्षान् विनाय मुग्धां माता तथा तसमुखेति पुनः प्ररोदीन् माता तनोतिरुचितं त्वरितं तवेति रोदे क्रिया समभारत एव वृत्ते पुरस्य मातरिचितादपि नागतायाम् जग्राहबालमतदैक्षतमात्रमार्गन् कापि क्रिया समव्यहारत एव बालम् कर्तव्यमौढ्यमविद्य निरूप्यता स्वातन् प्रभोजयत् करुकुलित्तकुलं प्रभक्वन् शीतं पयोऽपि सततं परिपाययन्ति यस्योष्णरोगमिति वेलमशङ्कताम्ब नूनं पिपासुरतिरोजति हन्त बालो निघ्नां दयाविरहितां परकृत्य सक्ताम् इत्याकुलग्रामपेच तदा प्रपन्नं पूर्णोदरं सुतमवैक्षत विष्णुपत्नीम् विशागम्य सकलं च ततः प्रवृत्तं विनां दस्तामिदं शिशिनोपभुक्तम् इतं विचिन्त्य तनयां बहुवर्जयन्त्य वीतं तयोतकुपितं मनसानुदत्तम् आरोग्यशालिनि तदापपुरेव पुत्रे विस्मैरतामुपजगाम जनन्यमुष्यः यस्य त्रिलोकजननी जननी विषेऽपि पीठेन विस्मयोवापसमस्तशक्ये स्तन्यं मुहुः किल ददौ जननी गृहीत्वा क्षेमायतं किमिल ददज्जनको च भावान् अन्योन्यजनोऽपि किलालयति स्म किन्तु सर्वोऽपि तन्मुखस्वासरसाय नोक्तः देवादिसद्भिरनुपालितदयादरेण देवात्मनैव विरदप्रदयानि शान्तम् अव्यक्तया प्रथमतो वदनेस्य वाण्या कालीन एवोनार्चितया विचक्रे रघिं कणं स्वयमतस्य निमेषचक्रे प्रसाद्गतिं परिचयेन किल क्रमेण विश्वस्य चेतितमहो यदनुग्रहेण सर्वं तदस्य पवनस्य विडम्बनं पुच्छान्तमच्छमवलम्ब्य कदाचिदेशं प्रतत्वजत्रजत एव निजर्षभस्म प्रायस्वितस्य सहसा स्वजनैरदृष्टो नानावनेषु चरतस्तृणानि उत्तुङ्गशङ्कलसितस्य महेशमूर्ते पादावृतावनितलस्य सुरेन्द्रकस्य आश्रित्य तस्य शुभभेयवैकदेशं बालो दिवाकरयोदयपर्वतस्य
लीलां करोति निगृहान्तरगोऽनुबालः कुपान्तरेण परितप्रकृतिस्वतन्त्रः इतं विचिन्त्य समुहस्वजनो विमुग्र्य अन्तानवेक्ष्यतनयं हृद्यापमापाम् बालस्य बालपरिलम्बनगोचरं तद् यच्च चापि वचनं वनगोचरोक्तम् यस्यायमैक्ष्यतजनशिशुमाव्रजन्ताम् एकाब्जकं वृषभता वृषभालकृतावलम्बम् चिन्तामणीन्द्रमिव चिन्तितं दरिद्रो विज्ञानमार्गमिव विष्णुपरं मुमुक्षो नष्टं च नन्दनमिति स्वजनोऽस्य लब्ध्वा नाथस्य तस्य तमनुग्रहमेव मेने लीलावसानसमये तदा कदाचित् कार्यो मनानुभवृत्तिं प्रचुरोद्यमानाम् रोद्देशनोऽस्ति धनिको ऋषे क्रीतिं प्रोवाच नन्दनमुखेन भुमेक्ष्यमन्दम् लीलाकरेण सकरेण सुकोमलेन बीजान्तराणि किलकानि चिदाशु तस्मै सिद्धार्थको विदनिष्टपदे यदादत्ततानि धनिको बहुमानपूर्वम् लक्ष्मीं सुतादिति वदन्ति भुजङ्गनेन कालान्तरे निजधने प्रतिष्ठितेऽपि साक्षादमानवनवाकृतिष्ठदेभे बीजच्चलेन पुरुषात्महो विशिष्टम् वासुदेवमिति वासुदेवता सत्कदाभिमनन्दनसञ्जनः वासुदेवमिति वासुदेवसन्नामकं विविधलीलमद्भकम् इति विहरति मुख्यं विष्णुदासेऽपि गूढे समजनिषुजनानां चित्तमानन्दपूर्णम् उदयति घनमालालीनभानौ च भानो ननु जननैलाब्धे लभ्यते रम्बिकासः इति श्रीमत्कविकुलतिलकत्रिविक्रमपण्डिताचार्यसुतनारायणपण्डिताचार्यविदिते श्रीमत्सुमध्वविजये महाकाव्ये आनन्दाङ्के श्रीवासुदेवक्रीडाप्रसादो नाम द्वितीयो सर्गः हरिः ओम् श्रीकृष्णार्पणमस्तु।